राम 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 राम। श्री राम संकीर्तन की जय। श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। श्रीमद् भागवतத்துல பூர்வார்த்தம் நம்ம பார்த்து பூர்வார்த்தம் பூர்த்தி பண்ணியாச்சு. இப்போ உத்தரார்த்தம் நம்ம பாராயணம் பண்ணோம். உத்தரார்த்தம் 10வது ஸ்கந்தத்தில் உத்தரார்த்தம் வந்து 49வது அத்தியாயத்தோட பூர்த்தி பண்ணி இப்போ 50வது அத்தியாயம் இப்போ பாராயணம் பண்ணணும். 50வது அத்தியாயம் பாராயணம் பண்ணலாம். இப்போ ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாபுராணம் दशमस्कन्धः उत्तरार्धः अथ पञ्चसप्तमो अध्यायः। श्रीशुकोवाच अस्ति प्राप्तश्च कंसस्य महर्षियो भरतर्षभ हृदयं वर्धरि दुर्गाते ईयदस्मात् विदुर्गृहान् पितृमहदराजाय जरासन्धाय दुःखिते वेदयं चक्रतुः सर्वम् आत्मवैदग्ध्यकारणं स तदभिप्राय स तत् अप्रियम् आहन्य स्वकामश्च युधो नृपः आयादभिम मह्यं कर्तुं दक्रुः परममुद्यमम् अक्षहिनिभि विंशत्यां वृषभिश्चापि सम्प्रतः यतुराचरितानिम मथुरामं जननत्य सर्वतो दिशम निरीक्ष्य तत्फलं कृष्णम् उत्पीडमिव मसाहरम स्वकुलं तेन संवृत्तमस्वजनं च वजाकुलं चिन्तयामास भगवान् हरिः कारणमानुषः तद्देशकालानुगुणम् स्वावतारप्रयोजनं हरिष्यामि बलं हेदत्तपविपालमध्यामाहिदं माहदेन समानिदं वश्यानं सर्वभुभुजम अक्षयिनिभिः संख्यातम बड़ास्परद कुंचरैः माघदस्तुन हंत विमोह्य सत्कर्ता बड़त्यमम वेदत्त अवतार अयम उपारहरणाय मेह संरक्षणाय साधनम कृतान्यशम वदाय च अन्याभि धर्मरक्षायै देह संप्रियते मया विरामायाप्य धर्मस्य कालः प्रभवत क्वचित् एवं च्यायुधुकोविन्दः आकाशात् सूर्यवक्षसौ तदा उपस्थितौ सत्यः ससुतव सपरिच्छदव आयुधानि च दिव्यानि पुराणानि यथोचयः दुष्पदानि ऋषिकेशः सङ्कर्षणमदाब्रवीत् पश्चास्य व्यसनं प्राप्तं यतो नाम तावतां ब्रवो एष ते राधा आयादः दैदानि आयुधानि च ज्ञानमस्ताय जह्यदत्त व्यसनात् स्वान् समुत्तरः यदत्तं हि न जन्मः साधुनामीश सर्वकृते तया विंशत्यनेकाख्यं भूमिर्भारापणुत्तये भूमिर्भारा अपगुरु मोरे भूमिर भारा अवगुरु मोरे भूमिर भारा हम अवगुरु यम समंत्रिता सखव तमसिदव रजनव पुरात निर्जक्मत स्वायुदत्यो परिणल्पि यसा आवृदो संगम तत्त्वं निर्मलयत्यः हरिदारुक सारथिः ततो अपुत् परसैन्याम हृदि यत्र सवे बधो दापः बाखतो विक्षेतं हे कृष्ण पुरुषात्मा न त्वया योत्तमिच्छामि हे बले नैकेन लज्जयः लुप्तेन हे त्वया मन्त्रन योक्ष्ये याहि बन्धुहन् दवनाम हि यदि सत्तः यत्यस्मात् धैर्यमुत्वः चत्वा मच्छरिच्छिन्नं देहं स्वर्याहि मां जहि शिवाणुवच नवेश्वराभिः तन्ते दर्शयन्त्येव पौरुषं न कृष्णिमो वचो राजन् आतुरस्य मुमुक्षुतः। श्रीशुकोवाच जरासुतस्ता अभिसृत्य माधवः महाबलोकेन बलीयसा आवृणुत् ससैन्ययानध्वजं वाजे सारथि सूर्यानलः वायुरिव प्रेरणुभिः सुवर्णताडध्वज चिह्नितौ ततौ अक्षयन्तौ हरिरामयोर्मृदे श्रियः पुराताडग अन्यकोपरम समाश्रिता समूहो स्वसुचार्पिताः हरे परानेक वयो मुखमुचाम मुहुग श्रीलिंगमुहात्युल्पणं वर्षपीडितम स्वसैन्यमालोक्य सरासराच्युतम व्यस्फोजयच्चार्ग सरासनोत्तमं कृष्णनिषाङ्गादत सन्दतच्चरण विकृष्य प्रभुञ्च शतभावनभोगान् निक्तनरदनकुञ्जर वाजपत्युषु निरन्तरं यत्पत्त आलादचक्रम् निर्मलकुम्भः कर्णो निवेद अनेकशो अपस्पदः सर्वभक्षकन्तरः हदास्त्वत्ज सूतनायकः पदातयश्चिन्नभुजोर्गन्तरः सञ्चित्यमानस्त्वज
देव वाजना अंगप्रसूतः सदसो असुकाभगाः उजाहयः पुरुषशेषगच्छवः हतत्विगत्तिव अयग्रह गुलाः अरोरमेण नरकेशशैलबल धनुस्तरङ्गायुधं गुल्मसङ्कुलाः अच्युरिघावर्तभयानः महामणिप्रवेगाभरण राश्म शर्कराः प्रवर्तिताभिर्भयावह मृधे मनस्विनं हर्षकरी परस्परं विनिग्धधारिन् मुसलेन दुर्मदान् संकर्षणेन अप्रिमेय तेजसा बलं तदङ्गार्णव दुर्गभैरवं दुरन्तपालं मगधेन्द्रपालितं स्वयं प्रणितं वसुदेवपुत्रयो त्रिक्रीडितं जगदीशदयो परम स्थितभवान्तम पवनत्रयस्य यः समीहते अनन्तगुणस्वलीलया न तस्य चित्रं परवक्षनिग्रहस्तदापि मध्यानुवितस्य मद्वन्द्यते दक्रः विरदमुतामह जरासन्दं महाबलं हदानीकावशिष्टासुम सिंह विभौजसा अत्यमाणं हदा राज्यमे आसे वारुणमानुषहे वारयामासु गोविन्दस्तेन कार्य चिकित्सयः समुक्तलोकनादाप्यां प्रेडितः वीरसम्मदः तपसे कथसङ्कल्पो वारिधः परि राजभिः वाक्यैः पवित्रार्थपदेर्नयनैः प्राकृतिरभिः स्वकर्म बन्ध प्राप्तो अयम यदुविस्ते पराभवः हदेषु सर्वानीकेषु प्रभावार्कपारतस्तदा वीक्षितः भगवतः महदान धर्मणा ययोः मुखन्तो अप्यक्षत बलो निस्तीर्णारिर्बलार्पणबलार्णवः विकीर्यमाणः कुसुमस्त्री दशैर् अनुमोदितः माधुरीरूपसङ्गम्यः विज्वरेन् उदितात्मभिः उपगीयमाणविजयः सोदमाखतवन्तिभिः सङ्गतुन्तुपयो नेतुर्वेरितुर्यान्नानेकशः वीणवेणमृदङ्कान्हे पुरं प्रविशति प्रभुः सिक्तमार्गो पृष्ठजनाम पताकाभिरलङ्कृतां निर्गुष्टं ब्रह्मकोशेन कौदुकापत्ततोरणां भक्ततोरणं विचयमाणं नारिभिरमाल्यदत्यक्षदाङ्कुरैः निरीक्षमाणः सस्नेहं प्रत्युत्वा खलितलोचनैः आयोधनगतं च वित्तमनन्तम वीरभूषणम यतुराचार्य तत् सर्वमाहृतं प्राविशत् प्रभुः एवं शब्दतसकृतस्तावत्यक्षहिनी बलः युधे माहुतो राजः यद्भिः कृष्णपालितैः अक्षिण्वंस्तद्बलं सर्वं वृष्णयः कृष्णतेजसा आदेशे स्वेषु अणिकेषु त्यक्तो अयात् अरिविन्द्रभः अष्टादश असंक्रामे आगामिनी तदन्तरः नारदप्रेषितः वीरः यमनः प्रत्युदश्यतः ररोधः मधुरामेत्य दृश्यभिर्लेच्छकोटिभिः त्रिलोके च अप्रेरितन्तो कृष्णेन श्रुत्वा आत्मसंविदां तं दृष्ट्वा अचिन्तयत् कृष्णः सङ्घर्षणसहायवान् अहो यदनं विजनं प्राप्तं यदो महत् यवन निरन्ते अस्मानत्य तावन् महाबलः माहुदो अप्यत्यवास्पो च माहुदो अप्यत्यवास्पो वा हरस्पो वा आगमिष्यति आवयदित्यतो रस्यः यत्यागतन्ता जरासुदः बन्धन वदिष्यत्यथवा नेष्यते स्वपरं बलिः तस्मादत्य विदास्यामो दुर्गं ते वदद्दुर्गमम् अत्र न्यादिं समादाय यवनं गादयामहे यदि समन्ते भगवान् दुर्गं त्वादृशयो जनम् अन्धसमुद्रकरगरं कृष्णात् अद्भुत कृष्ण अद्भुतम् आशीकरत् दृश्यते यत्र हि त्वाष्टम विज्ञानं शिल्पनैपुण्यम् अधचत्वर वीतिभिर्यथा वास्तु विनिर्मितं सुरत्रम रत्या वास्तु विनिर्मितं सुरत्रम रतोत्यान विचित्रोपवनान्वितं हेमशङ्के दिविस्पृक्विषि स्फाटिकाट्टलगोपुरैः राजतारकुडैः क्वष्टज हेमकुम्भिरलङ्कृतैः रत्नकोडे गृहे हेमैः महामरगतस्थलैः वास्तुष्पदीनां च गृहे अरबिभिश्च निर्मितं चातुर्वर्ण्य जनाकीर्णं यद्देवगृहोल्लसत् सुधर्मं पारिजातं च महेन्द्र प्राहिणत् हरेः यत्र चावस्थितो मत्यधर्मेण युज्यते श्यामिककर्णान् वर्णः खायान् शुक्लान् मनोजवान् अष्टनिधिपतिः केशान् अष्टौ निधिपतिः कोशान् लोकपालो निचोदयान् यत् भगवता दत्तम् आदिवित्यं स्वसिद्धये सर्वं प्रत्यार्पयामासुः
हरो भूमिकते तत्त्वयोः प्रभावेणः नित्वासाल्पजनम हरिः अजाबालेन रामेण कृष्णः समणुभिमन्त्रितः यज्जहाम फलद्वारात् तत्त्वमाली निरायुधः श्रीहरि नमः शरणं शरणं गोपिकार्जुनस्मरण गोविन्द गोविन्द। श्रीहरि नमः शरणं गोपिकार्जुनस्मरण गोविन्द गोविन्द। जय जानकीकांत स्मरण जय जय राम राम। मनुष्य स्वामी की जय। आदिक पंचाशत्तमोऽध्यायः। श्रीशुकोवाच एवं विलक्ष्य विनिष्क्रान्तं श्रीशुकोवाच तं विलक्ष्य विनिष्क्रान्तम् उज्जिहानं विवोढुपम दर्शनीयतमं सास्यामं पीतकौशेयवाससं श्रीवत्सवक्षसं प्रातः कौस्तुभामुक्तकन्तरं ऋतुदीर्घचतुर्बाहम् नवकञ्चारणेक्षणं नित्यप्रवृतं श्रीमत् सुखवालं सुचिस्मितं वहारविन्तं विप्राणं स्फुरन्मकरकुण्डलं वासुदेव ह्ययमिति पुमान् श्रीवत्स लाञ्छनः चतुर्भुजारविन्दाक्षो हनुमाल्य अधिसुन्दरः लक्ष्मणैर्नारद प्रोक्ते नान्यो कविदमर्हति निरायुधश्चलन् भद्रं योत्स्ये अनन्यनिरायुधः यदि निश्चित्य पुनः प्राप्तवन्त अनमुगम अन्वदावज्जकुक्षस्तम दुरापमपि योगिनाम हस्तप्राप्तम इवात्मानम हरिणा स पदे पदे नीतः दर्शक्यता दूरे दूरं यवनेषु अतिगन्धरम पलायनं यदुकुले जातस्य दवच्चोदितं दावज्जातस्य दवलोचितम यदि अनुगतो नैन प्राप हदाशुभः एवं शुक्तासि भगवान् प्राविशत् गिरिकन्तरम स्वाभिः प्रविश्य सत्रान्यम शयानम तदृशे नरम अन्वसतो रमाणिः शेदे मामिह सायुध साधवत् इदमत्वाचतं मूढस्तम अतः समताडयत् सवत्ताय चलं सत्तः साले उन्मील्य रोचनः दिशो विलो भयन् पार्श्वे तमात्रिक्षत् अवस्थितं स तावत् तस्य पृष्ठस्य दृष्टिपादेन भरतः देहजैनाग्निना तक्तो भस्मसात् अपवत् क्षणात् राजवाचको नाम स पुमान् ब्रह्मण कस्य किं वेद्य ये वच कस्मात् गुहां तद्गतः शिष्ये किं तेजो यवनात्मनः। श्रीशुवाच स इक्ष्वाकुकुले जातः मान्तातृ धनयो महान् वचुकुन्द इति ख्यातः ब्रह्मण्य सत्यसङ्करः स याचितः सर्वकाले इन्द्रात्यैरात्मरक्षणे आश्रयेभ्यः परित्रस्तैस्तत्रक्षाम स्व अखरुचिरं लत्तवहं ते स्वपालम वचुकुन्दमतः कुर्वन् राजन् विरमदापत्सत्यपवन्नः परिपालनात् परित्यज्य गज्जम निखतकण्टकम् अस्मन् पालयतो तेरः कामस्ते सर्वे पूज्यतः सदा महेश्यो भवदन्यादयो अमात्यमन्त्रिणः प्रजाशतुल्यकालीयः नादना सन्ति कालितः कालो बलियान् परिणाम भगवान् ईश्वराव्ययः प्रजाकालयते क्रीडेन पशुपालो यदा पशून् परमृणेष्वपत्यन्ते हृदे कैवल्यमत्यनः यग एवेश्वरस्तस्य भगवान् विष्णुरव्ययः एवमुक्तसवैः देवान् अभिवन्त्य महायशः असेष्ट गुहावेष्ट यत्रया देवदत्तया स्वाभं यादव्यस्तु मध्ये बोधयेत्वाम् अचेतनः सत्त्वयः दुष्टमात्रस्थो भस्मीभवद् तत्क्षणात् यवनः भस्मसान्निधे भगवान् सत्त्वदर्शकः आत्मानं दर्शयामास मुचुकुन्दाय धीमते मुचुकुन्दाय धीमते तमालोक्य गणश्यामं पीतकौशे वाससं श्रीवत्सवक्षसं भ्राजत् कौस्तुभेन विराजितं चतुर्भुजं रोचमाणं वैजयन्त्यश्च मालया चारुप्रसन्नवर्णं स्फुरन् मकरकुण्डलं प्रेक्षणीयं त्रिलोकस्य साण्डरागस्मितेक्षणम् अभिच्य वैषमं मत्तमृहेन्द्रोदर उदार विग्रहं पर्यगच्छन् महावृत्तिस्तेजसा तस्य दर्शितः शङ्कितः शनैराजः दुर्दशमे तेजसा मुचुकुन्दोवाच क्व भवानिः सम्प्राप्तः विशिभे विभिन्ने गिरिगह्वरे पत्रं पद्मफलाशाख्यं विचरसौरकण्टके किं स्वेत् तेजस्विनाम तेजः भगवान् वा विभावसुः सूर्य सोम महेन्द्र वा लोकपाल अपरे अभिवा मन्यत्वं देवदेव नम त्रयाणम पुरुषशपं यद्वादशे महात्मान्तं प्रदीपप्रभया यदा सुश्रुतम् अव्यलीगम् अस्माकं नरकप्रभः स्वजन्म कर्मगोत्रभः कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्रः स्वभः शत्रुबन्धवः मुचुकुन्द इति प्रोक्तो यवनास्मात्मज प्रभो चिरप्रजागरशान्तो नित्रयोबहदेन्द्रियः सया अस्मिन् वचने कामं कर्णाप्युत्तापितो अवतरः स्वाभिः भस्मीकृतो नूनम आत्मीयेनैव पापणाः अनन्तरं भवान् श्रीमन् लक्षितो अमित्रसातनः तेजसादे अभिषेक्येन भूरितष्टं सप्तमः हदोजसो महाभः मानिनीयो असि देहि नाम एवं सम्भाषितो राज्ञा भगवान् बोधपावनः प्रत्यः प्रसम्बाल्य मेघनाद गभीरया श्रीभगवान् जन्म कर्मापिदानानि सन्ति मे अंग सगसः न शक्यन्ते
अणुसंख्यादम अनंतत्वान्मयाभिः अजितगजं से महे फातिमान उरचन्मभिः गुणकर्माभिधारण है नमे जन्मानि अर्घचित् कालत्रयोपपन्नानि जन्मकर्माणि मे द्रवः अनुक्रमन्त वनैवान्तं गच्छन्ति कर्मशयः तदा तदाप्यत्य तदाप्यत् तदाप्यत्य धनान्यङ्क तदाप्यत्य नदान्यं तदा तदा तदाप्यत्य धनान्यङ्क शुनस्व कदतो मम विज्ञापितः विरिञ्चेन पराहं धर्मगतये भूमिर् पुराहं धर्मगतये भूमिर्वारायमाण नाम असुराणाम शाया च अवतीर्णः यतुकुलः गृहे आणकुदन्तभिः वदन्ति वासुदेवेधिः वसुदेवसुदम इमाम कालनेमिर्लहदः कप्सः प्रबलफलं पात्याश्च स सत्पुरुषः अयं च वदनो यत्नो अयं च यवनः दत्तो राजंसः दिक्पचक्षुषः सोऽहं तवानुगृहात् तमं गृहमेताम् उभभागतः प्राप्यतः प्रचुरम सर्वं त्वयाहं भक्तवत्सलः वरानबलेश्वर राजर्षे सर्वं कामान् तदामिदे मां प्रपन्नो जनः कश्चिन्न भूयः अर्हति स्वचिदम शिशुवाच इत्युक्तस्तं प्रणं जाह मुचुकुन्दौ मुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरणं मुचुकुन्दवाच विमोहितायम जनयेश बाह्यः तदीयया त्वां च ददीय त्वां न भजत्यनन्तदुःखे सुखाय दुःखप्रभवेषु सज्जते गृहेषु योषितु पुरुषस्य वञ्चितः लब्धा जना दुर्लभम अप्यमानुषम कदंचित अव्यंगम अयत्नतो अणगः पातारविन्तं न भसत्यनसन्मदिर गृहान्तु कोपे पतित यथा पशु ममेश बालाजितः निष्फलो वधो राजसयोन्नत्तं मतस्य भूपतेः मत्यात्मपुत्रेः सततारकेश कोश आसज्यमानस्य दुरन्तचिन्तया कलयपरस्मिन् कड़कुट्यसन्निभे निरूढमाणः नरदेव इत्यहम यदो रदे बाष्पपदात्यनीकभिः गां पर्यटस्त्वा गणयन् सुदुर्मदः प्रमत्तमुच्चैरिकृत्य चिन्तयः प्रवृत्तलाभं ऋषिकेश लालसम तमप्रमतः सहसा विपत्यसे सुल्यलिहानो अहिरिभागमन्तकः पुरा रदेर्हेम परिष्कृतैश्चरणमदङ्कचैर्वा नरदेव संस्कृतः स एव कारणः तरत्ययेन दे फले वर विष्णुमि भस्मसंज्ञितः निजत्य दिक्चक्रम बोधविग्रहो वरासनस्त समराजवन्तितः गृहेषु मैदुन्य सुखेषु योषितां क्रीडामिह पुरुष ईशनीयधे करोति कर्मणि तव सुनिष्ठितौ निवृत्तभोगस्तदपेक्षया तदत् पुनश्च भूयैमहं स्वराडिति प्रवृत्तदर्शन्न सुखाय कल्पते भवाभवर्गब्रह्मदेव यदा भवेत् जनस्य दर्शच्युत सत्समागमः सत्सङ्गो यस्य तदैव सद्गदौ परावरेशे सयि जायते मदिः मन्ये ममानुकृह ईशदे कृतः राज्यानुपन्तापगमो यदृच्छया य प्राप्यते साधुभिर्येकसत्यः गणमविवीक्षद्भिर् अखण्डभूमिभिः न कामया अन्यं तप पातु सेवनात् अकिञ्चन प्राप्त्यतमात् परमविः आरत्यकस्तं शववर्गदं हरिः गृणीदार्यः परमात्मवन्तनम् अस्मप्रशिचाशिष ईश सर्वतः रजस्तम सत्त्वगुणानुपन्तनाः निरिञ्चनं गुणमत्वयं परमत्वां ज्ञप्तिमात्रं पुरुषं भुजां जहम चिरमिह प्रजिनात्तप्यमाणो अनुदावे आविदृषडपित्रो आलप्तशान्ति कथञ्चित् शरणतः समुपेदस्तत् पदाब्जम परात्मन अभिमृतम अशोकम पाहि मा आवन्नमीश श्री भगवाच सार्वभौमः महाराज पतिमदिष्टैव मुलोचिता अर्हि प्रलोभितस्यापि न कामिर्विहता यतः प्रलोभितः वरिर्यत्वम् अप्रमादाय निर्वृत्ति तत् न धीर्मय्यैकभक्तानाम् आशभिर्विद्यते क्वचित् विज्ञानानाम् अभक्तानां प्राणायामादिभिर्मनः अक्षणवासनम् अक्षीणवासनं राजन दृश्यते प्रणपत्तितम सर्वशरस्वमह्यं कामं मय्यावेशित मानसः अस्त्यव नित्यता दुःखं भक्तिर्मय्य अणपायिनी शास्त्रधर्मस्थितः जन्तुन न्यवधिर्मृगयादिभिः समाहितस्तत्तपसा जक्ष्यगम मदुभाषितः जन्मन्यानन्तरे राजन सर्वबोधसुहृत्तमः उत्पात्युजवरस्त्वं वै मामुपैष्यसि केवलम् श्रीहरिण गोविन्द गोविन्द अदत्ते पंचाशत्तमोऽध्यायः श्रीशुकोवाच इत्थं स अनुगृहीताः कृष्णेनैक्ष्वाकुणन्तनः तं परिक्रम्य सन्नं जः चक्राम मुखामुखात् स वीक्षक्षुल्लगाणमत्यन पशुन् विरुद्ध वनस्पतिन्
मत्त कलियुगं प्राप्तं जगामः दशमुत्तरामं तप सत्तायुध तिरोह निस्संगो मुक्त संशयः समादाय मनकृष्णे प्राविशत् गन्धमातरम् पदरी आश्रमम् आसत्य नरनारायणालयम् सर्वतंत्र सह शांत तपसा आराधय हरिम भगवान पुनरावृज्य पुरीं यमनवेष्टिताम् आत्मम्लच्च बलम निंदे तदीयं द्वारकां हतनम नीयमाणे दनहि कपिर दिवश्चाच्युत चोदिदेः आजकाम जरासन्धस्तयविंसत्यानि अनिकेभः विलोक्य वेगलपसम दिवसन्यास्य माधवः मनुष्य चेष्टमापन्नो राजन पुत्रवदत्रुदम विहाय वित्तं प्रचुरम अभिदभः वीरविदवत् पत्रं पत्रफला साक्ष्यं चेरदुर्बहुयोजनम अलायमाणो तदृष्टः मावतः प्रवसन् फले अन्वदावत् रथानीहे ये शयोर प्रमाणरित्ते प्रदत्य दूरं संसत्तव तुंगमारो सदां गिरिम दर्शनाख्यम भगवान नित्यता यत्र वसति गिरहो निलीनावज्ञाय निलीनावाज्ञाय निलीनौ आज्ञाय आदिकं च पदं तपः ततः गिरिमेदोभिः समन्तत अग्निमद उत्सृजन् अदवत्पत्यतरस दह्यमान तडादुभौ तसेक योजना तुंगान निवेदितुर अदो विहि अलक्ष्यमाणो निपता रिपुणः मासानिकेन यदुत्तम सुपरम फलदायादो समुद्र परिकाम नृपः स्वाभिः भक्ताभिधिः पुषः मन्वानो वरकेशव फलमाकृष्य सुमहन महदान माहतो ययुः अनत्ताधिपतिः श्रीमन्रेवदं सदाम ब्रह्मणः चोयधः प्रादत् फला येदि पुरोदितम भगवानपि कोपिन्त कोपयेमे मुरुत्वः वैदर्भ्यं भीष्मसुदां श्रियो मातरम स्वयंवरे प्रमथ्य तरसारक्षः साल्वादिं शैत्यपक्षकर्णे पश्यतः सर्वलोकानां दाक्षपुत्रः सुदामिव अजवाच भगवान् भीष्मसुदां रुक्मिणीं रुचिराणम् अजवाच भगवान् भीष्मसुदां रुक्मिणीं रुचिराणम् राक्षसेन विदारण उपयेमे इति सुतम भगवान् स्वोतिमिच्छामि कृष्णस्यामिदतेजसः यदा मागत साल्वादिनी दत्वा कन्यामुपाहरत् ब्रह्मकृष्णकथा पुण्यः मात्पीर्लोकमलाभः कोणतुच्येद सुन्पणः सुदग्न्यो नित्यनूतनः श्रीशुवाच राजा आसीत् पिष्मको नामः विदर्भाधिपति महान् तस्य पञ्चापवन् तत्र कन्ये गच्छ पराणः रुक्म्याकर्च रुक्मरथो रुक्मबाहुर् अनन्तरः रुक्मकेशो रुक्ममाली रुक्मिणी येषां स्वसरस्वती स्वपसत्य महन्तस्य रूपविद्य गुणाश्रियः गृहा कदर्गी यमाणास्तम मेरे है शतसमुखपदिम कामवत्य लक्षणौदार्य रूपशीलो गुणाश्रयाम कृष्णस्य सदृशं वाद्यं भ्रमत्वडं मनोददेः बन्धनामिच्छताम तादम कृष्णाय बहिनीं तृप तदहो निवाद्य कृष्णत्वित् रुक्मिचैत्यममन्यत अदवेद्यासिदाभङ्गी वैदर्भ्यं धर्मणा प्रशमं विचिन्त्याप्तम त्वचं कश्चित् कृष्णाय राहिनत् तदम द्वारकं समप्यच्य सदि हरिः प्रवेशितः अवस्यदात्यं कृष्णमासीनम काञ्चनासनः दृष्टः ब्रह्मण्यदेवस्तम् अवरुह्य निजासनात् उपवेश्यार्ह्यान् चक्रे यदा आत्मानं दिवोपस्करं भुक्तपन्तं विश्रान्तम् उपगम्य सदां गतिः पाणिनाभिप्रसन्न पादो अव्यक्रस्तम् अपृच्छत् कश्चित् पूजबलश्रेष्ठः धर्मस्थः वृत्तसम्मतः वर्तते नाधिकृच्छनः सन्तुष्टमनसः सदा सन्तुष्टो यर्हि वर्तेतः ब्राह्मणो येन केनचित् अहीयमानः स्वधर्मात् यस्याखिल कामदुःख असंतुष्ट असुकुल्लोहान् आप्नोत्यपि सरसहागिञ्चुराभिः सन्तुष्टसेदः सर्वकविचरः विप्रण स्वलाभसन्तुष्टान् साधुनबोध सुहृतवान् निरङ्कारिणः शान्तान् नमस्य सरसा सकृते काचिद्वः कुशलं ब्रह्मणरचित अस्य यस्य हि अजः सुखं वसन्ति विषये बाल्यमानः स मे प्रियः यदस्तमाहुतो दुःखं निस्तीर्यः यदिच्छः सर्वनः ब्रूहि गुह्यम ब्रूहि कुच सर्वं न ब्रूहि अगुह्यम चेत् किं कार्यं करवामदे एवं संप्रश्न ब्राह्मणः परमेष्ठिनः गृहीतते खेनः तस्मै सर्वम् अवर्णयत् रुक्मिणी उवाच श्रुत्वा गुणान् भुवनसुन्दरसुन्वदान्ते निर्विश्य कर्णविवरे हरदो अङ्गदापं प्रभुं दृशमताम अखिलात्तलाभं तय्याच्युता विशदि चित्तमपत्रकं मे कात्वा मुखन्तमहतिकुलशीलरूप विद्योभये द्रविडतामपि रात्मतुल्यं वीरापतिं कुलपतिं न प्रणीत कन्या काले नृसिंह नरलोकमनोभिरामं तन्मे मनोभिराम नरलोकमनोभिरामं तन्मे भुवन खलुपतिरङ्गयायाम् आत्मात्पितश्च भवदो अथ विभो विदेहि मा वीरभागमभिमर्शद चैत्य आरते
वामाय वर्ण मृगपतिर बलिम अम्बुजाक्ष उत्तिष्ठ तत् नियम प्रदेव विप्र गुरुपाक्षणादिभिः अलम भगवान् परेशः आराधितो यदि कदा कज एत्य पाणिम कृष्णादिमेन तमकोश सुधादज्ञे स्वभाविनी तम अजितत्पहने विदर्पाण गुप्त समेत्य प्रदनापतिभिः परितः निर्मत्य चैत्य अहतेन्द्र बलं प्रसख्य मां राक्षसेन विधिनत्तः बीजशुल्काम अंतपुरांतरचरिम अणिहत्य बन्तुस्त्वाम्बुत्वहे कादमिति प्रवदां युवायं पूर्वेत्युरस्ति महति कुलदेव पूर्वेत्युरस्ति महति कुलदेवी यात्रा पूर्वेत्युरस्ति महति कुलदेवी यात्रा यस्यां बहिं नववधूरे गिरिजाम् उपेयात् यस्यां पंकजराज स्नपनं महान्तो वाञ्छन्ति मुमापदिर् इव आत्मतमो अवहत्यै यस्याम्बुजाक्षरलभेय भवत्प्रसादं जह्यमसन् यदकृष्ण छतजन्मभिः स्यात् पुराणोवाच इत्येतत् मुख्यसन्देश यद्देव मया आहतः विमृश्य कर्तुं यच्छात्र क्रियतं तदनन्तरम् श्री हरि नमः शरण गोपिका जीवन गोविंद गोविंद आदव 53 श्री सुवाच वैदर्भ्यासादु संतोषं संविहेतनन्तरः प्रवेक्य पाणिनः पाणिमे प्रवसन्निधमब्रवीत् श्री भगवानुवाच फलाहमपि सत्यचित्तो नेत्रं च न लभे शिष्णिषि वेदहं पुनः तेषां मोत्वाह निवारितः ताम् आनयिष्ये उन्मत्तः राजन्यापसदान् मृतेन मत्परमाणवत्याङ्गीं वेदसो मत्परम् अणवत्याङ्गीं वेदसो अग्निशिखामिव शिशुवाच उत्वाहर्षं च विज्ञायुर्पिण्यहमतसतः रथं संयोजितामासु दारुकेत्याह सारथिमें सजास्महे शैप्य सुग्रीव मेघपुष्प बलाहगैः युक्तव्रतोपाणि हस्तव प्राञ्जलिः अकृतः आरुह्य रस्यन्तमसौर्य त्यजमारोप्य दुर्नगैः आणता देखरात्रेण विदर्पान् अगमत् हरिः राजा सुकुण्ठितपतिः पुत्रस्नेहवसङ्गतः शिशुबालः यस्मां कन्यां दास्यन् कर्मण्यकारयत् परमसंभ्रष्टसंसिक्तं मार्गदत्या चतुष्पदं शत्रुध्वजपदागाभिस्तोरणैः समलं कृतं शक्तन्तमाल्य आभरणैः विरज अम्बरभूषितैः जुष्टं स्वीकुरुषैः श्रीमत् गृहे अगुरुद्युपितैः पितॄन् देवान् समर्प्य विप्रांश्च विधिवन् नृपः भोजयित्वा यथा न्यायं वार्षिकामासमङ्गलं सस्नातं वसतिं कन्याम् अकृतकौतुकमङ्गलाम् अहतां सुखयुक्तेन घोषितं भूषणोत्तमैः रघुः रामसामरुग्य यजुर्मन्त्रैर्वत्वा रक्षां त्यजोत्तमः पुरोहित अद्रवित् वै जखाव गृहशान्तये किरणरूप्य वा संसि तलांसः गुडमिश्रितान् आदत्तदेनश्च राजा विधिवितामन्वरः एवं चेतिपतिः राजा तमघोषः सुतायवैः कारयामास मन्त्रग्नेः सर्वमप्युदयोचितं मदच्युद्भिर्गजानिकैः चंदन हेममालिभिः तस्यास्पसङ्कुलैः सैन्यैः भरित कुण्डलयैः तं वै विदर्पाधिपतिः समप्यत्याभिपूज्य च निवेशयामास उन्मुदः कल्पितान्यनिवेशने तत्र स्वल्पचरा सन्ततन्त्रवक्तो विदततः आजग्पुश्चैत्यपक्षीयः पौण्ड्रकात्या सकर्षसः कृष्णरामत्विषो यत्तः कन्यां चैत्याय साधितुं यज्ञागत्य हरेत् कृष्णरामचर्यदिभिर्कृतः योत्स्यामः संहतास्तेन निश्चितमानसः आजग्पुर्पुजः सर्वे समक्रबलवाहनाः सत्त्वे दत्त भगवान् रामः विवक्षीयं नृपोद्यमं कृष्णं चैकं कथं हर्तुं कन्यां खलः संकितः परिणमहदासात्तम प्रातस्नेह परिप्लुतः त्वरितः कुञ्जनं प्राकात् प्रजास्मरतपत्तिभिः भीष्मकन्या वरारोह काङ्क्षन्त्यागमनं हरिः सत्यापत्तिं पश्यन्ति प्रजास्याचिन्तयत् तदा अहो त्वयामान्तरित उत्वाहमे अल्पराधसः न गच्छत्य अरविन्दाक्षो नाहं व्यज्ञत्र कारणं स्वभिः अत्यभिः मत्सन्देशः हरो जत्सुजः अभि मयि अणवत्यात्मा स्पृष्ट्वा किञ्चित् जुगुप्सितं मत्पाणिकर्हणे अणं नायादित् हि कृतत्यमः दुर्भगायं न मे तातः नानुकूलो महेश्वरः देवीन्ब विमुखा गौरी पुत्राणि गिरिजा सदिः एवं चिन्तयति बालः गोविन्दहृतमानसः न्यमीलयद कालज्ञ नेते शाश्रुकलाकुले एवं वत्वा
प्रदीक्षन्त्य गोविन्दागमनं तव मम ऊरुर्भुजो नेत्रमस्फुरन् देवभाषिणः अधः कृष्णविचिविनिष्टिष्टः स एव सत्तमः अन्तःपरचरिमे देवी राजपत्रिं ततः सह मां साधम सहस्रवदनम् अव्याक्रात्मगतिम् अव्यक्र आत्मगतिम सदी आलक्ष्य लक्षणाभिज्ञा समप्रत्यज शुचिस्मिता अस्य आवेदिकत् प्राप्तं ससंसार यतनन्तरं वक्तव्य सत्यवचनम् आत्म उपनयनं प्रति तमा कथं समाज्ञाय वैदिक्य सृष्टमानस न पश्यन्ति ब्राह्मणाय प्रियमन्यन्न प्रियनन्यन्न नाम स प्राप्त सत्त्व स्वदुहितुर उत्वाह प्रेक्षणोत्सुकौ अव्यातनुकोशनः रामकृष्ण समर्पणैः मधुवर्गं वाणीयः वासंसि प्रतांसि सह अवयनान्याभिष्टानि विधिवत् समुपोजयत् द्वयोर्निर्वेशनं श्रीमत् उपकल्प्य महामतिः ससञ्जयो धारणकयोर् आदित्यं विदते यथा एवं समेदानं यथा वीचिं यथा वयः यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत् कृष्णमागतमागन्यः विदर्भपुरवासिनः आगत्य नेत्राञ्जलिभिः अवस्तन्मुखपङ्कजं हास्यव वाद्यापविदं रुक्मिण्यर्हति नावरः असौ अपि अनवत्यात्मा वैष्म्यः समुचितपतिः किञ्चित् स्वचरन् यन्नस्तेन दुष्टस्त्रीलोककृत् अनुकृष्णादुकृष्णादो वैदर्भ्यः पाणिमच्छदः एवं प्रेम कलापत्ता पठन्ति स्म पुरोगसः कन्यः चान्दपुरात् प्राकात् पठद्गुप्ताम्बिकालयं रात्यां निर्मिलितयोः दष्टं भगवान्यः पादपल्लवं सा चाणुध्यायिनी सम्यङ् मुहुन्तचरणाम्बुजम् यदवङ्मातृभिः सात्तं सखिभिः परिवारितः गुप्तः राजपणिः भूधुरः सन्नेत्र उच्यतायुधः मृदङ्गसङ्गपणव सद्दूत्यपेत्यस्य जगतिः नानोपहारबलिभिः आरमुख्यः सकर्षः सगन्धवस्त्राभरणैः पत्न्यः सलङ्कृतः गायन्तश्च स्तवन्तश्च गायकः वाद्यवादकः पादकः परिवादिः पदं जग्मुः सोदमागतवन्तः आसत्यते सदनं पौदपादकराम्बुजा अवसृश्य सजे सन्तः प्रविवेश अम्बिकान्तिकं तां वै प्रवेशः बालमविदिज्ञः प्रयोषदः भवानीम् अंतर्या चक्र भवपत्नी भवान विदाम नमस्ये त्वाम्बिके अभीक्षम स्वसंतान युताम शिवाम वो यतिर्मेह भगवान कृष्णस्तदनु मोदताम आद्भिर्गन्धाक्षरे लोभैर वासशंग माल्यभूषणैः आणोपहार बलिभिः प्रदीपाबलिभिः पृथक् विप्रस्त्रियः पदिमदिस्तदा विप्रस्त्रियः पदिमदिस्तदा दैः समभोजयत् लवणापोपताम्बूल खण्डसूत्रफलक्षभिः तस्य स्त्रियस्तः सुप्रदुः शेषं योजिर आशिषः प्राप्यते नमश्चक्रे शेषं च चक्रुः वधुः मणिव्रतमदः त्यक्ता निश्चक्रामाम्बिका गृहात् प्रकृह्यपालनः वृद्धिं रत्नमुत्रोपशोभिनः तां ते मायामिव वीरमोहिनीं सुमध्यमं कुण्डलमण्डितारणं श्यामं नितम्बार्पितं रत्नमेखलां यञ्चस्तनिम कुन्तल संकीर्षणाम सुचिस्मितं बिम्ब पलादरत्युदे सोणायमानत्विजं कुन्दकुट्मलां पदा चलन्ति कलहंसकामिनीं सिञ्चत् कलानूबर दामशोभिनः विलोक्य वीरः मुमुः समाकरः यशस्विनस्तत्कृतहृष्यार्थितः यां वीक्षते उदरहासबिडापलोकहृदचेतस उज्जितास्त्रः वेदक्षुदव कजरतास्पगदा विमूढः यात्राचलेन हरिये अर्पयदिम स्वशोभाम शैवं शनै चलयदिः चलपद्मकोशम प्राप्तिं तदा भगवतः प्रथमेक्षमाण उत्साह वामखरजै अलघान् अपाङ्गैः प्राप्तन् हरियैक्षद उत्साह वामखरजै अलघान् अपाङ्गैः प्राप्तन् हरियैक्षद नृपण तत्स्य अच्युतं स ताम्राजकन्या गतमारुक्षदिम यहर कृष्णो त्रिशतं समीक्षदं रतं समारोप्य सुवर्णलक्षणं राजन्यचक्रम परिभूय माधवः अदो ययुवराज पुरोगमिः शनिः सुकालमत्यादिव भागहर्तहरिः तम्माननः स्वाभिभवम यशक्षयम हरे जरासन्दवश न सेहिरे अहो दिगस्मान यश आत्ततन्वनाम गोविर्हृदम केसरिणां मृगैरिव श्रीहरि नमः गोविंद गोविंद अध छतु पंचाशत्तमोऽध्यायः शिशुवाच ये सर्वेषु सर्वतः वाहन आरुह्य दंसितः स्वैः बलैः परिक्रन्त अन्वयोर्तत्कार्मुकः प्राणापदत आलोक्य यादवानीकयोधवाः
हस्तस्तत् सम्मुखा राजन् विस्पृज्य सदनुषिदेः अश्वपृष्ठे गजस्कन्धे अथो वस्ते च कोविदः मुमुचे सारवर्षणे मेघ अतिष्पो यदा पत्तिर्परम सरासारैश्चन्नम वीक्ष सुमत्यमः सविडम् अक्षतत् सविडम् अक्षतत्वक्रम भयविह्वललोचनः भगस्य भगवानाहमास्म मयिर्वामलोचने विनश्यत्य अग्नैवेदत्त तावगहे सत्रवं कुलम देशम तत्विक्रमं वीरः पदसङ्घर्षणात् यः अमृष्यमाण महाराज जक्रोर हय गजान हयदान वेद सरांसि अदिनम अश्विनाम गजनाम भवेः सगुण्डल क्रीडानेः सोष्णीशानि चकोरिसः हस्तसासि गदेश्वासा खरबः उरवो अङ्ग्रियः अस्वास्पदर नागोष्ठ करमध्य शिरांसिज्य अस्वास्पदर नागोष्ठ करमध्य शिरांसिज्य अन्यमान बलानिक विष्णुवीर जयकांक्षिभिः राजन विमुखः त्यक्कुल जरासन्त कुलत्सरः शिशुबालम समप्यत्य हृदयदार विवादलम नष्टत्वशं गदोत्साहं शिष्यत्य वदनम् अपूर्वन् ओभो पुरुष साधुः दुर्मनस्यामिदं त्यज न प्रियो राजन् निष्ठा देहेषु प्रदृश्यते यथा तारमयि योषं नृत्यते बहुकुहके चयम् एवं येष वरतन्त्रो अयमीह्यते सुखदुःखयोः सौरे सप्तदशाहम्बैः संयुगानि पराजितः त्रयोविंशतिभिः सैन्यजिज्ञेयगमहं परम तथाप्यहं न शोचामि न प्रहृष्यामि कस्यचित् कारणदेव युक्तेन जानन वित्राविदं जगत् अधुनाभिः वयं सर्वे वीरयोधवः पराजितः कल्कतन्त्रयोधभिः कृष्णपालितैः दिवो जिज्ञुराधुना काल आत्मानुसारिणीं तदा वयं विजयश्यामः यदा कालप्रदक्षिणः एवं सशो प्रबोधितः मित्रचैत्यो आघातसानकपरम अधशश परस्ते अभि यस्वं संपरं नृपाः ऋक्मिति राक्षसत्वाहं कृष्णवित्तावसन् असगन् ससूं पृष्ठतो अन्वगमत्तु कृष्णम् अक्षहिन्या तदा वल्हे ऋक्म्यमस्य समर्थः सर्वदं सर्वभूपजं प्रदीक्षणे परिजक्ते महाबाहो दंसितः स सरासनः प्रतिजज्ञे महाबाहो दंसितः स सरासनः आहत्वा समरे कृष्णम् अप्रत्यूह्य च रुक्मिणीं रुकुलितं न प्रवेक्ष्यामि सत्यमेतद् ब्रवीमि वः एतत्तरमार्ह्य सारथिं प्राह सत्परः चौर्य अस्मन् यदा कृष्णस्तस्य मे सम्यकं भवेत् अद्य खनिजपाणिने गोपालस्य सुदुर्मदेः देश्ये निर्जमदं ज्ञानं ससामेः तस्मिन् हृदः विगतमाण कुमदिरे ईश्वरस्य अप्रमाणवित् तदेन ह्यनुकोविन्तं दृष्टदृष्टे त्यदाह्वयत् धनुर्विकृष्य वसुतरं जग्ने कृष्णं स्त्रिभिः सरहि आह छात्र क्षणं दृष्टयत्नं कुलवंशन अत्र यासि सुसारं मेह युष्मित्वा त्वांशवत्भिः हरिशैत्यमदं मन्थमायनः कोडयोधनः मायावर्णमे हदो बाणैः सहिता मञ्चतारिकां स्मयन् कृष्ण धनुश्चित्वा शर्भिर्विव्यात रुक्मिणम् अष्टभिश्चतुर्ः वाहन द्वाप्यं सदं तजं तभिः न चान्यत् तनुरातायः कृष्णं विव्यात पञ्चभिः तैस्ताडितः सरोगैस्तु चिच्चेत् तनुरक्षितः पुनः अन्यत् उपादत्त तदप्यच्युनत्यव्ययः परिकपट्टिसंसरम शर्मासि शक्तिदोमरौ यच्यतायुधमादत्तः तत्सर्वं स्व अजिनद्धरिः तदो रथ तव प्रत्यः कर्कपाणिर्जिगांसया कृष्णमप्यत्रवत् कृतः पदङ्गैव पावकम् तस्य चापदतः कर्कम तरसश्चर्म चेषुभिः चित्वा आसिमादते रुक्मिणीं हन्तमुत्यतः दष्पपात्रवदत्यागम् रुक्मिणी भयविह्वलः पदित्वः पादयोर्वत्तुरवाच करणं सदि योगेश्वर प्रमेयात्मन् देवदेव जगत्पदे हन्तुं नार्हसि कल्याण भ्रातर्मे महाभुज शिशुवाच दया परित्रास विकम्पिता अङ्कया स च वसिष्यन् मुखरुक्तकण्ठ्या कादर्य विसंसित हेममालिः गृहीतपादकरुणो न्यवर्तत शैलेन भगवत्वः तमसादिकारिणं सस्पर्शुगेशम प्रपन्न व्यरूपयत् तावन्ममर्थ परसैन्यमद्भुतं यदु प्रवीरा नलिनीं यदा गजाः कृष्णान्तिकम् उपप्रजः ततुषस्तत्र रुक्मिणं तदा बोधं हतप्रायं दृष्ट्वा सङ्घर्षणो विभुः यमच्च वक्तुं कर्णः भगवान् कृष्णमप्रवृत्त आसीत् प्रथमं त्वया कृष्ण कथमस्मन् जिगुप्सितम्
असात्विदं त्वया कृष्ण कथमस्मत् जुगुप्सितम् पवनं स्पर्शज्ञाषणं वैरक्यं सुगतपतः मैवास्मन् सात्यसो यदा तत्र वैरक्यचिन्तयः सुखदुःखदो न चान्यः अस्ति यदा सकृदबुक्कबोमान् मन्त्रवदर्थदोषो अवीन मन्त्रवदमर्कदि त्याजस्वेनैव दोषेण अध किं खण्ड्यते पुनः क्षत्रियाणामयं धर्मः प्रजापति विनिर्मितः राजाभिः प्रातुं हन्यते येन घोरतरस्ततः राजस्य भूमिवित्तस्य श्रियमाणस्य तेजसः मानवहान्यस्य बाह्यतः श्रीमतान्त श्रीपन्तिः तपेयं विषमा भूत्य सर्वबोधिष्य दुष्कृतां यन्मन्यस्य सदा पत्रं सुगतं पत्रमग्नेयवत् आत्ममोह नृणां वेष कल्प्यते देवमायया सुहृत दुष्कृत उदासीन इति देहात्ममानिनाम एक एव परोक्षात्मा सर्वेषामपि देहिनां नानेव कृष्यते मूढव्यता ज्योतिर्यथा नभः देह अत्यन्तमान्येषः तस्य प्राणगुणात्मकः आत्मदैवजया कृतः संसार यदि देहिनम् अनात्मनो अन्येन नात्मनो अन्येन संयोगो वियोगश्चासदि तथेतत्वात् तत् प्रसिद्धे प्रसिद्धे तत्प्रोपाप्यम यथा रवे जन्मातस्तुते कस्य गृहानात्मनः क्वचित् फलानामेव दैवेन्दोर् निधिर्हस्त्यास्य गुहुरिव तदा सयन आत्मानं वशिकानं फलमेव वपः अनुभुङ्क्ते अत्यसत्यर्थः तदा आप्नोत्य अबुधो भवम् तस्मात् अज्ञानजं सौखम् आत्मशोच विमोहनम् सत्त्वज्ञानेन विस्मृत्य स्वस्था भव शुचिस्मृते शिशुवाच एवं भगवता तन्विहितामेनः प्रतिबोधितः वैमनस्य परत्यज्य मनोबुद्ध्या समाददे प्राणावशेष वसुष्टो तिग् आदबलप्रभः स्मरणविरूपकरणं वदतात्म मनोरथः चक्रबोधकरणं नाम निवासाय महत्परम आहत्वा तुर्मतिं कृष्णम् अप्रत्युह्य यवियसि मे कुण्डिनं न प्रवेक्ष्यामि इत्युक्त्वा तत्रावसत्तु वृषः भगवान् विश्वकसुतां एवं निर्जत्य भूमिपान् परमाणीय विधिवत्तु उभये होदत्वः तथा महोत्सवो नृणाम यदुपद्यम गृहे गृहे अभूत् अनन्यभावानां कृष्णे यदुपदो नृप नरा नार्यस्य मदितः प्रमष्टमणिकुण्डलाः पारिभर्तुम् उवाच कुरु पारियश्चित्रवासितोः पारिभर्तुमुपाचक्रुर्वासितोः सा विष्णुपुर्वित्तवितेन्द्रकेदभि विचित्रमाजाम्बररत्नलोकात्मतोरणैः अपप्रदित्वाद्युपक्लुप्त मङ्गलैरावूर्णकुम्भागुरु द्रौपदीभिः शक्तमार्गा पदचिद्भिर् आहुतपृष्ठभूपुचाम अजित्वास्तु फलमृष्टरम्भापूवो रङ्गापूवोपशोभिता पुरसञ्चय कैकयः वितर्क यदुकुन्तयः यदो मुमुदेः तस्मिन् सम्भ्रमात् परिदापदाम ऋक्पिण्यहारणं सत्त्वा गीयमाणं तदसुधः गुरु संजय कैकय्या वितर्क कुरु संजय कैकेय्या वितर्क यदुकुन्तयः यदो मुमुतिरे तस्मिन् सम्भ्रमात् परितापदाम ऋक्पिण्यहारणं सत्त्वः गीयमाणं तदस्ततः राजानुराजकन्याश्च बभूवुर्वृषविस्मिताः द्वारकायाम् आगत्य राजन् महामथपुरोगसम् ऋक्पिण्या रमया वेदं दृष्ट्वा कृष्णं श्रियपदिम रामोत्व सीतापति मरि रुक्मिणी कृष्ण से द्वारकायाम् अपुत्राजन् महामोदपुरोगसम् रुक्मिण्या रमया वेदं दृष्ट्वा कृष्णं श्रियपदिम रुक्मिणी कल्याणं रुक्मिणी कल्याणं दृष्टनिकरं श्रेष्ठ परिपालनं பண்ணிட்டு பகவான் கல்யாணம் பண்ணிடுறாரு ருக்மிணிலாம் வந்து ஓரம் கட்டிட்டேன் அவங்களாம் நாஸ்தி பண்ணிட்டு பகவான் துவாரகையில் கல்யாணம் பண்ணிடுறாரு துவாரகாயாம் அபுத் ராஜன் மகாமதக புரோகசாம எல்லாம் சந்தோஷமா இருக்காங்க பக்தர்லாம் சந்தோஷமா இருக்காங்க துஷ்டர்லாம் வருத்தவராங்க பக்தர்லாம் சந்தோஷமா இருக்கிறாங்க சிசுபாலன் தயாசந்தன் ருக்மிணி பால துஷ்டர்லாம் துக்கப்பட்டு இருக்கிறாங்க பக்தர்லாம் சந்தோஷப்படுறாங்க ருக்மிணி கல்யாணத்தில் द्वारकायाम अबुत राजन महामोदपुरोगसाम ऋक्मिण्या रमया वेदं दृष्ट्वा कृष्णं श्रियपदिम दृष्ट्वा कृष्णं
कृष्ण कृष्णम श्रियपदिम कृष्ण कृष्णम श्रियपदिम कृष्ण कृष्णम श्रियपदिम कृष्ण कृष्णम श्रियपदिम श्रीमद भागवती महापुराण द्वारकायाम अपुत्राजन महामोद महामोद पुरुष गोस्वामी विपिन्या रमयोपेदम दृष्ट्वा कृष्णम श्रियपदिम श्रीमद भागवती महापुराण परम राम दर्शन स्कंदे उत्तरार्थे विपिन्यत्वाखे सदपंचाशत्तम अध्यायः सदपंचाशत्तम अध्यायः सदपंचाशत्तम अध्यायः सदपंचाशत्तम अध्यायः सदपंचाशत्तम अध्यायः सदपंचाशत्तम अध्यायः श्रीशुकुवाच कामस्तु वासुदेवं स रक्तप्राक्तसुतमन्यना देहोपपत्तिके भूयस्तमेव प्रत्यपद्यत श्री अग्निमश्रमिः गोपिकाचरणस्मृत श्रीशुकुवाच कामस्तु देवांस श्रीशुकुवाच कामस्तु श्रीशुकुवाच कामस्तु वासुदेवांस रक्तप्राक्तसुतमन्यना देहोपपत्तिके भूयस्तमेव प्रत्यपद्यत श्री देहोपत्ति शेषभुवाच कामस्तु वासुदेवं स दत्तप्राकृतोत्तमन्येन देहोपपत्तिके भूयस्तमेव प्रत्यपद्यत श्रीहरि नमः शरणः गोपिका जन स्वामी गोविंद गोविंद सीतापति राम रुक्मिणी गणतोड़े गोपति बनिपो अंजय नारायण राम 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 अदद अंशाख्यान आराधना ಏಳಾದ ನಾள் ಪೂರ್ತಿ ರಾಮ ರಾಮ 12 ಅಂತಾರೆ ರಾಮ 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 सीतापति राम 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 श्री राम सिंह की जय आंशय स्वामी की जय षष्ठी प्रजाप्य परिवार अंतम न्यायन मार्गेण महिमैषः कोब्रह्म लभ्यशोमस्त नित्यं लोकाः समस्ता सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावत् करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि सर्व श्रीरामार्पणमस्तु श्रीकृष्णार्पणमस्तु गणपति बनिना सीतापति राम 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 श्री राम सिंह की जय आंजनेय स्वामी की जय सर्व साधु मंडली की जय राम राम सतगुरु महाराज की जय सतगुरु महाराज की जय सर्व साधु मंडली की जय राम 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 सतगुरु महाराज की जय सर्व साधु मंडली की जय राम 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 राम